Prayers of Arjuna. Arjuna उवाच। कृष्ण कृष्ण महाबाहो भक्तानाम् अभयङ्कर त्वमेको दह्यमानानाम् अपवर्गोऽसि संसृतेः। त्वमाद्यः पुरुषः साक्षात् ईश्वरः प्रकृतेः परः। मायां युधस्य चित्शक्त्या कैवल्ये स्थित आत्मनि। स एव जीवलोकस्य माया मोहितचेतसः। विधत्स्ये स्वेन वीर्येण श्रेयो धर्मादिलक्षणम्। तथायां चावतारस्ते भुवो भारजिहीर्षय। स्वानां चानन्यभावानाम् अनुध्यानाय चासकृत्। हरे कृष्ण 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 हरे हरे, हरे राम राम राम।